गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। महता इदं प्रमोदस्य आस्पदं यत् कोरोना महाव्याधेः कालात् प्रवर्तमाना एषा व्याख्यानमाला वर्तते। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषण केन्द्रस्य व्यासायन ट्रस्ट परिचालितस्य व्यासश्री शतज्ञानदीप व्याख्यानमाला विशेषस्य भारतीय ज्ञान परंपराम् आश्रित्य इदं तृतीयं पुष्पं प्रवर्तते। अत्र आभासीय पटल माध्यमेन इयं व्याख्यानमाला प्रवर्तते। तत्र आध्यक्षं संविभूषयन्तः अस्माकं मान्यमान्याः कविषु प्रगल्भाः सुकवयः स्वनामधन्याः संस्कृतस्य च भास्वा रूपाः आचार्याः गुरुकल्पाः गुरवः एव हरे कृष्ण शतपथी महाभागाः। येषाम् आशीराशी अद्य मम्मटीयम् औपम्य मन्त्रं जञ्जपिष्यते इति तान् प्रति सादरं प्रणामः। एवमेव अस्य एव कार्यक्रमस्य विषय प्रस्तावकत्वेन समुपतिष्ठन्ते सेवानिवृत्ताचार्याः विशिष्ट काव्यशास्त्रिणः जगन्नाथ संस्कृत विश्वविद्यालयस्य साहित्य विभागाध्यक्षचराः आचार्यः प्रमोद चंद्र मिश्र महोदयः मन्ये ते सन्ति अथवा युक्ताः भविष्यन्ति इति। एवमेव कार्यक्रमस्य समन्वयकाः आचार्याः बुद्धेश्वर षडंगी महाभागाः श्री राधा माधव दर्शन संस्कृत महाविद्यालयस्य मणिपुरस्थस्य आचार्याः इमे साहित्यादि शास्त्र विचक्षणाः। अहं यदा शैक्षणिक सूचनार्थ समूहं यदा विलोकये तदा एते संस्कृतस्य सूचना प्रसारणे संस्कृत क्रियाकलापे संस्कृत समवाय परिदृश्यन्ते। एते महानुभावाः अपि मया नम्यन्ते। एवमेव अस्य कार्यक्रमस्य संयोजकत्वं निभालयन्तः आचार्य प्रशांत कुमार महला विश्वविद्यालयस्य संस्कृत विभागाध्यक्षाः सन्ति। एतेपि नमस्कारः पुरस्क्रियन्ते सभाज्यन्ते। एवमेव आभासीय पटल माध्यमेन काव्यरसज्ञं काव्यरसं च निस्सारयितुम् आगताः काव्यरसिकाः क्षेत्रेषु कृतभूरि परिश्रमाः संस्कृत बान्धवाः आचार्याः सहाचार्याः सहायकाचार्याः संस्कृतस्य विद्यार्थिनः शोधार्थिनः गवेषकाश्च तान् सर्वान् अपि यथायथं प्रणिपत्य अहं स्वनिर्दिष्टं विषयम् आरब्धुम् अभिलषामि। मान्याः यत् मह्यं प्रदत्तः विषयः वर्तते काव्य प्रकाश दिशा उपमा विमर्शः इति। तर्हि वयम् उपमा विषये बहुधा श्रुतवन्तः शृण्मश्च। उपमा नाम उपसमीपे मीयते परिच्छिद्यते अनया इति उपमा इति विग्रहवाक्यं भवति। उपसर्ग पूर्वकात् मांग माने जौ होत्यादिक धातोः आतश्चोपसर्गे इत्यनेन अंग प्रत्यय
आम प्रत्ययेन उपमा शब्दः निष्पद्यते। अकर्तरि च कारके संज्ञायाम् इति सूत्रेण इदम् उपमा पदं पंकजवद योगरूढ़ं भवति। तर्हि उपमा शब्दस्य कः अर्थः नाम सादृश्यम्। सुंदर सादृश्यम् इति उपमालंकारः। उपमा वयम् अनेन क्रमेण उपमायाः आद्यन्यास विच्छित्तिः, उपमायाः उपजीव्य शास्त्रेषु वेद निरुक्त व्याकरणादि शास्त्रेषु उपमायाः संदर्शनम्, तदेन च काव्य शास्त्रेषु उपमायाः पल्लवनम्, एवं च परिनिष्ठितम् उपमा लक्षणम् आचार्य मम्मट रीत्या वयम् आलोचिष्यामः। तद्घटकी भूततया च वयम् सादृश्यम् साधारण धर्मः उपमानो उपमेयोपादान रहस्यम् एवं च इत्येते बिन्दवः अत्र आलोच्यन्ते। बान्धवाः शृण्वन्तु, उपमायाः यद्यपि उपमा सादृश्य मूलकाः अन्येऽपि अलङ्काराः सन्ति, यथा प्रतिवस्तु, ससन्देह, निदर्शन, दृष्टान्तः, तुल्ययोगिता, अनन्वयः, उपमेय उपमा, उत्प्रेक्षा आदयः। तत्र तेषु मूलभूततया सौकुमार्यातिशयतया इयम् उपमा प्रथमम् आलङ्कारिकैः निरूपिता अस्ति। अस्य प्रथम वर्णनस्य इदं रहस्यम्। वयं यथा सामान्यतया जानीमः, उपमा नाम उत्कृष्टेन अनुत्कृष्टस्य वस्तुनः तुलना उपमा। उत्कृष्ट वस्तु के साथ अनुत्कृष्ट वस्तु की तुलना को उपमा कहते हैं। यद्वा उत्कृष्टेन गुणवद वस्तुना अनुत्कृष्टस्य गुणवद वस्तुनः तुलना सादृश्यम् उपमा इति। यथा सागर सा गंभीर हृदय हो, किरिसा ऊंचा जिसका मन इति हिंदी साहित्ये उपमा दृश्यते। तो सागरम गिरिश्च उपमानम, हृदयम मनश्च उपमेयम, पुनश्च गंभीर ऊंचा इति साधारण धर्मः, सा इति उपमा ज्ञापक शब्दः। अनुसरण कर्तृकत्वेन वर्णितः वर्तते। यथा कोऽपि नायकः कान्तायाः अनुसरणं तदाकृष्टतया करोति, तथैव एषः भास्वान् उषसम् अनुधावति अनुगच्छति। तो अनेन वक्तुं शक्यते उपमायाः प्रथम दर्शनं वेदे। एवमेव शुक्लयजुर्वेदस्य माध्यन्दिनी शाखायाम् उपमायाः जत्र बाणाः सम्पतन्ति कुमारविशिखा इव इत्यादिषु मन्त्रेष्वपि तत्र उपमा दृश्यते। एवं निरुक्त ग्रन्थेऽपि आचार्य यास्केन त्रिविधाः निपाताः उक्ताः। उपमार्थकाः, अर्थोपसंग्रहार्थकाः, पादपूरकाः। त्रिषु उपमार्थक निपातेषु चत्वारः निपाताः वर्तन्ते। इव, न, चित्, नु। इव शब्दः लोके वेदे च उभयत्र सादृश्यार्थे उपमार्थे प्रयुज्यते। न इति शब्दः लोके निषेधार्थे, वेदे निषेधार्थे, सादृश्यार्थे च प्रयुज्यते। एवमेव चित् शब्दः अनेकेषु अर्थेषु प्रयुज्यते। चित् निपातः कदाचित् सम्मानार्थे, उपमार्थे, निन्दार्थे। यथा आचार्याश्चिदिरं ब्रूयात् ददिचित् कुलवासास् चिदाहर। एवमेव नु इत्यपि निपातः अनुप्रश्नार्थे, हेत्वर्थे, उपमार्थे प्रयुज्यते। यथा वृक्षस्य नूते परुहूतवयाः कथं नु करिष्यति प्रश्नार्थी। एवं तत्र एवं वक्तुं न शक्यते यत्
यास्कात् पूर्वम् उपमायाः चर्चा एव नास्ति। निरुक्ते यास्कः चर्चयति गार्ग्य नाम कश्चित् आचार्यः पंचविधाम् उपमां चख्यौ इति। तत्र एकं उपमायाः लक्षणं प्राप्यते। प्रथमं लक्षणम् उपमा यत् तत् अतत् सदृशम्। उपमा यत् तत् अतत् सदृशम् नाम अर्थात् मुखं चन्द्रस्तु नास्ति किन्तु चन्द्र सदृशम् अस्ति इति आशयः तत्र दत्तः। एवमेव पाणिनीयं व्याकरणम् अपि उपमां वर्णयितुम् आत्मानम् अवरोद्धुं न अपि परत्। पाणिनीय व्याकरण में भी उपमा को वर्णन करने से अपने को रोक नहीं पाया पाणिनीय व्याकरण। वो भी उपमा के विषय में इतने शब्द प्रस्तुत करते हैं। उपमा, उपमान, प्रतिवस्तु, सामान्य आदि शब्द जो है, प्रतिमा आदि वहां उपमावाचक शब्द वहां मिलते हैं। एवमेव उपमा विषये अति 50 सूत्राणि पाणिनीय व्याकरणे प्राप्यन्ते। यथा वयं जानीमः चिदिति चोपमार्थे तुल्यार्थे रतुलोपमाभ्यां तृतीयान्यतरस्यां जीविकोपनिषदावौपम्ये ऊरूत्तर पदादौपम्ये। एवं तो व्याकरण शास्त्रेपि उपमायाः कृते भूरिशः सूत्राणि तत्र लिखितानि सन्ति। एवमेव वयम् आलोचयामः गौतम सूत्रेपि उपमान प्रमाणे गौरिव गवयः इत्यत्र तत्र उपमा संकेतिता वर्तते। उपमानं तत्र सामीप्यम् इत्यर्थः। सामीप्यम् उपमानम् इति सूत्रं तत्र प्राप्यते। इदं इतः परं नाट्यशास्त्र यदा काव्यशास्त्रम् आलोचयामः ततः पूर्वमस्ति नाट्यशास्त्रम्। रससम्प्रदायस्य इदं अलङ्कारेषु अवश्यं स्थापिता वर्तते। उपमा रूपकं चैव दीपकं यमकं तथा इत्यादि क्रमेण यथा जानीमः। अत्र अप्पय दीक्षितः सादृश्य मूलकेषु समस्तेषु अलङ्कारेषु उपमायाः एव प्राधान्यम् इति तु सर्वैः आलङ्क्यते। रुद्रता किम् अलङ्कार सर्वस्वकारः रुय्यकः। रुय्यकेन अलङ्काराणां यद् वर्गीकरणं कृतमस्ति तत्र रीतिः भिन्ना वर्तते। तत्र सादृश्य मूलकं, विरोध मूलकं, न्याय मूलक एवं क्रमेण तत्र अलङ्काराः वर्गीकृताः सन्ति। आचार्य अप्पय दीक्षितेन तु सादृश्य मूलकेषु समस्तेषु अलङ्कारेषु उपमा एव तत्र नटी इव भूमिकां परिवर्तयति। कथ्यते च उपमा यत्रैका शैलूषी सम्प्राप्ता चित्र भूमिका भेदान् रंजयति काव्यरंगे नृत्यन्ति तद्विदां चेतः। नाम उपमा एका नटी एव वर्तते। यथा नटी कदाचित् दमयन्तीं, कदाचित् च शूर्पणखां, कदाचित् च सीताम् अभिनयति, तद् इयम् उपमापि कदाचित् उपमेय उपमा मुखेन, कदाचित् अन्वय मुखेन, कदाचित् उत्प्रेक्षा मुखेन, कदाचित् ससन्देह मुखेन च तुल्य योगिता मुखेन एव बहिरायाति। तत्र मूलम् उपमा एव अस्ति। तत्र अयमेव आशयः वामनेन अपि उक्तः। प्रतिवस्तु रूपमा प्रवृत्ति प्रपंचः। तत्र प्रतिवस्तु प्रवृत्ति रूपमा प्रपंचः नाम समस्तानां सादृश्य मूलकानां अलङ्काराणाम् उपमा एव प्रपंचः। एते उपमायाः विस्ताराः सन्ति इति वक्तुं शक्नुमः। एवमेव केनचित् कविना तु उपमा कविवंशस्य माता इत्येव व्याख्यातम्। अलङ्कार शिरोरत्नं सर्वस्वं काव्यसम्पदाम् उपमा कविवंशस्य मातेवेति मतिर्मम एवम्। अनया रीत्या वयं ज्ञातुं शक्नुमः उपमायाः
संदर्शनम नाट्यशास्त्रात् आरभ्य अलंकार शास्त्र पर्यन्तं प्राप्यते, किंतु उपमायाः परिनिष्ठितं लक्षणं परिनिष्ठितं स्वरूपम् एतावतापि अवशिष्टं वर्तते। पश्यन्तु, तल्लिखितम् अस्ति भामहेन उक्तम् अस्ति विरुद्धेन उपमानेन देशकाल क्रियादिभिः उपमेयस्य यत् साम्यं गुणलेशेन सोपमा। अलंकार शास्त्रे उपमायाः परिनिष्ठितम् इदं लक्षणम् ऐदं प्राथम्येन कुत्रचित् प्राप्यते, तत्तु भामह कृत काव्य अलंकारेण। नाम भिन्नेन उपमानेन गुणलेशतः उपमेयस्य यत् साम्य वर्ण्यते तत्र भवति उपमा। ध्यातव्यं, तत्र उपमा गुणलेशतः एव भवति। यदि इदं न स्वीक्रियेत तर्हि उपमाने उपमेये च सादृश्यं कथं कल्पयितुं शक्यते। चंद्रमुखी, तत्र चंद्रः आकाशतलावच्छिन्नः, मुखम् एतद् भूमितलावच्छिन्नम्, द्वयोः महत् पार्थक्यमस्ति, महती भिन्नता वर्तते। किन्तु आह्लादकत्व रूप सादृश्येन चंद्रेण मुखम् उपमीयते, अतः चंद्रमुखी। तो इति तु स्वीकार्यमेव, उपमा गुणलेशेनैव भवति, आंशिक गुणेनैव भवति। तत्र उपमानोपमेय विचार संदर्भे उपमानं नाम किम्, उपमेयं नाम किम् इति निरूपणावसरे वामनस्य काव्यालंकार सूत्रवृत्तौ सुसुन्दरं व्याख्यानं वर्तते। तदस्ति उपमानं नाम उपमीयते सादृश्यम आनीयते येन तद उपमानम। उपमान का अर्थ है जिससे सादृश्य लाया जाता है वह उपमान है। उपमेयम नाम यद उपमीयते तद उपमेयम, उपमेयम नाम यद उपमीयते, जिसकी तुलना की जाती है, जिसका सादृश्य किया जाता है वो उपमेय है। इसलिए उत्कृष्टेन गुणेन अनुत्कृष्टस्य वस्तुनः तुलना उपमा। उपमेयम नाम यद उपमीयते न्यून गुण वस्तु तद उपमेयम इति। एवमेव तत्र उपमानम उपमेयं च एतौ द्वौ अपि शब्दौ संबंधिनौ, नाम संबंधी शब्दौ, द्वयोः एकस्य उपादानेनैव अपरस्यापि बोधः भवत्येव। तर्हि द्वयोः पृथक् उपादानस्य किं रहस्यम्? यथा व्याकरणे उपमितं व्याघ्रादिभिः इति सूत्रं वर्तते, तत्र व्याघ्रादिभिः इत्यनेन उपमानम् एव व्याख्यातमस्ति, उपमेयं तु नोक्तमस्ति। अतः उपमानस्य उपादानेन उपमेयस्य ग्रहणं स्वतः भवति। तर्हि भवद्भिः उपमानोपमेयोः प्रथम उपादानं किमर्थं कृतं? तत्र उच्यते उपमानोपमेयोः प्रथम उपादानं लोक प्रसिद्धि ग्रहणार्थम्। यतोहि उपमानस्य उपमेयस्य च न कस्यापि वस्तुनः तदेव उपमानं तदेव उपमेयं भवितुमर्हति यद् लोक प्रसिद्धमस्ति। कार्यकारणयोः अनेन कथनेन कार्यकारणयोः उपमानोपमेय निरासः कृतः वर्तते। क्वचित् कार्यकारणयोः उपमा न भवति, नाम इदमेव स्पष्टयितुं सूत्रे उपमानोपमेयोः ग्रहणं वर्तते। एवमेव वयम् अग्रे चलामश्चेत् यथा कथन आचार्य दंडी कृतस्य उपमा विशेषस्य स्वरूपं यदि पश्यामः, यथा कथंचित् सादृश्यं यत्रोद्भूतं प्रतीयते उपमा नाम सा तस्याः प्रपंचोऽयं प्रदर्श्यते। नाम उपमानोपमेयोः वैचित्र्यपूर्णं यत् सादृश्यम् उद्भूतं भवति। सादृश्यम् अस्ति किन्तु वैचित्र्यपूर्णं नास्ति।
सुंदरम नास्ति चमत्कार जनकम नास्ति तत्र उपमा भवितुम् नार्हति। अर्थात तो उपमान में वो कथंचित सुंदर सादृश्य यदि उद्भवति तत्र उपमा व्यवहारः कर्तव्यः। वयं वक्तुं न शक्नुमः यत् उपमानम् उपमेयस्य कियत् प्रतिशतम् उपमानं भवेत्। मतलब हम ये नहीं कह सकते हैं कि उपमान उपमेय का इस कोटि का चाहिए। जैसे साहित्य शास्त्र में शब्द जब साहित्य का निर्वचन हुआ तो ये कोई नहीं कह पाया कि उस अर्थ के लिए इस पैरामीटर का शब्द चाहिए या इस शब्द के लिए इस पैरामीटर का अर्थ चाहिए। वहां अलग बोल दिए, संत की तरह बोल दिए और कह दिए कि अहम अहमिका जो है वो सुंदर अर्थ को प्रतिपादित करने के लिए शब्द चाहिए और वह उसी शब्दानुगुण अर्थ भी चाहिए। शोभाशालिता प्रतिकाप्य सब अन्यूनातिरिक्तत्व मनोहारिण्य वस्थिति जो कहा, उस ऐसे ही उपमान की उपमेय के प्रति और उपमेय की उपमान के प्रति जो संशुद्धि जो का प्रतिशत किसी ने वर्णन नहीं किया, किंतु जयदेव ने किया है। जयदेव के उपमा लक्षण से उदाहरण से कुछ हम जान सकते हैं कि उपमान कितनी शुद्धता का चाहिए। तो लिखते हैं उपमा यत्र सादृश्य लक्ष्मी रुल्लसति द्वयोः हृदये खेलतो रुच्चै स्तनवंगी स्तनयोरिव एकः स्तनः उपमानम् अपरश्च उपमेयः वर्तते द्वयोः कीदृशं वैभिन्यं भवति तादृशम् उपमानम् अत्र उपमेयं प्रति इष्यते। अतः यतः द्वयोः हृदये खेलतोः उपमा स्तनयोः शोभा चमत्कारिणी भवति तादृशी शोभा उपमानोपमेयोः अवश्यं भवेत् इति तत्र जयदेवेन किञ्चित् संकेतितम्। पश्यन्तु, इदानीं वयम् आचार्य मम्मट दिशा आलोचयामः। आचार्य मम्मटेन काव्य प्रकाशस्य दशमे उल्लासे उपमा निरूपणावसरे अर्थालंकार निरूपणावसरे प्रथम उपमा एव निरुक्ता। तत्र साधर्म्यम् उपमा भेदे इति उपमा लक्षणं क्रियते। साधर्म्यम् उपमा भेदे इति, तो भेदे साधर्म्यम् उपमा इति अन्वयः भवति। तो भेदे इति सप्तम्यन्तं पदम्, साधर्म्यं प्रथमान्तं पदम्, उपमा इति प्रथमान्तं पदम्। तो उपमा इति लक्ष्यदलम्, भेदे साधर्म्यम् इति लक्षणदलम्। तो भेदे सति साधर्म्यं समान धर्मः साधारण धर्मः उपमा इति। एतावता व्याख्यानेन कृतस्य लक्षणस्य परिनिष्ठितः अर्थः अभिप्रेतार्थः कः नायाति। तर्हि तत्र साधर्म्य इति पदमेव विचारयोग्यं वर्तते। कथमिति चेत् साधर्म्यं नाम सम्बन्धः, साधर्म्यं नाम सम्बन्धः। तर्हि सम्बन्धः कः? तर्हि सम्बन्धस्य स्वरूप विषये दर्शनेषु उक्तमस्ति सम्बन्धः द्विधा भवति। न सम्बन्धस्य लक्षण विषये उक्तमस्ति सम्बन्धः द्विष्टः एकः, अनुयोगी प्रतियोगी भिन्नः, विशिष्ट बुद्धि नियामकः इति। संबंधो हि संबंधिभ्यां भिन्नः द्विष्टः एकः पुनश्च विशिष्ट बुद्धि नियामकः इति संबंधस्य व्याख्यानं पठ्यते। तर्हि यथा दंडी स्वामी इत्यत्र इति विचारयामः। दंडी स्वामी, तो स्वामिनः दंडे संबंधः वर्तते, स्वामिनः दंडे संबंधः वर्तते और दंडस्य च स्वामिनी। तो यस्य यत्र संबंधः भवति सः भवति प्रतियोगी और यत्र संबंधः भवति सः भवति अनुयोगी। तो स्वामिनः संबंधः दंडे वर्तते, ठीक है। अतः स्वामिनी संबंध वर्तमानात् पश्यन्तु और दंडः अनुयोगी वर्तते।
अयम यह संबंधः आधाराधेय रूपः न तु स्वामी पदेन कथयितुं शक्यते न च दंडपदेन कथयितुं शक्यते दंडीपदेन वा अर्थात संबंधिद्वय भिन्नः वर्तते और एषः संबंधः स्वामिनी अपि वर्तते दंडेपि वर्तते तो दुष्टा अस्ति और स्वामी निष्ठा संबंधः भिन्नः दंड निष्ठा संबंधः भिन्नः इत्यपि नास्ति एकः एव अस्ति इत्यनेन एवं विशिष्ट बुद्धि न्यायमकः वर्तते नाम दंड विशिष्ट स्वामी विशेषकः आधाराधेय रूप संबंधः नाम स्वामी प्रतियोगिक दंडानुयोगिकः दंड विशिष्ट स्वामी विशेषक रूपः अयं साधाराधेय अथवा संयोग रूपः संबंधः तर्हि अत्रापि चर्चा भवति साधर्म्यम् इत्यनेन संबंधः तर्हि अस्य कः प्रतियोगी कः अनुयोगी वयं जानीमः प्रतियोगी नाम यस्य संबंधः और अनुयोगी नाम यत्र संबंधः अत्र यथा राजपुरुषः राजप्रतियोगिकः पुरुषानुयोगिकः संबंधः तद्व अत्र कः प्रतियोगी कः अनुयोगी पश्यन्तु साधर्म्यम् इत्यत्र साधारण धर्मः प्रतियोगी उपमानम् उपमेयं च अनुयोगी ठीक है साधारण धर्मः प्रतियोगी उपमान उपमेयं च अनुयोगी साधर्म्य संबंध विषये तत्र एवं वदामः चेत् उपमानोपमेय गतः नाम साधारण नाम प्रतियोगी उपमानोपमेय गतः संबंधः साधारण धर्म विशिष्टः उपमानोपमेय गतः संबंधः नाम साधारण धर्म स एव संबंधः स एव साधर्म्य पदेन उच्यते ऐसा हम कह सकते हैं। फिर साधर्म्य पद को देखें तो समानः धर्मः ययोस्तौ सधर्माणौ इत्यनेन धर्मादनिच इति सूत्रेण धर्मादनिच केवला अनिच प्रत्ययः भवति पुनश्च समानस्य छन्दस्य प्रभृत्युदर्केषु इत्यनेन समान इति पदे स आदेशः भवति सधर्माणौ न तो समान धर्माणौ तो समानः धर्मः गुण क्रिया रूपः ययोस्तौ सधर्माणौ सधर्मणोः भावः साधर्म्यम् एवं तो इत्यने एवं रीत्या विग्रह वाक्यं कृत्वा एतावतापि अर्थः तावान् न स्फुरितः तत्र भर्तृहरेः एका कारिका वर्तते कृत्तद्धित समासेभ्यः संबन्धाविधानं भाव प्रत्ययेन नाम समासोत्तरवर्ती भाववाची यदि भाववाची प्रत्ययः भवति तर्हि तस्य अर्थः संबन्धः अत्र समासान्तं पदं वर्तते सधर्माणौ तदुत्तरं वर्तते भावे स्येन प्रत्ययः सधर्मणो भावः तर्हि स्येन प्रत्यय भाव रूपस्य स्येन प्रत्ययस्य कः अर्थः संबन्धः अतः साधर्म्यम् इत्यस्य अर्थः भवति संबन्धः नाम साधारण धर्मः एवं दर्शनेष्वपि प्रकृतिजन्य बोधे प्रकारीभूतः अर्थः भावः भाव प्रत्ययस्य तत्र अर्थः उच्यते प्रकृतिजन्य बोधे प्रकारीभूतः यः अर्थः घटयामः सधर्मन् इति पदं वर्तते तत्र बहुव्रीहि समासः तेन नाम बहुव्रीहि समासः नाम बहुव्रीहि प्रकृतिः तया बहुव्रीहि प्रकृत्या जन्यः यः बोधः वर्तते कः बोधः
संबंधिनौ सधर्माणौ इति बोधे तत्र प्रकारीभूतः कः? प्रकारीभूतः वर्तते संबंधः, स एव अर्थः भावप्रत्यय। तो यत्र कुत्रापि समासान्तेभ्यः तद्धितेभ्यः कृदन्तेभ्यः शब्देभ्यः पश्चात् भावार्थकः कश्चित् प्रत्ययः भवति तर्हि तस्य अर्थः संबंधः एव भवति इति निश्चयम्। अतः साधर्म्यम् इत्यस्य अर्थः साधारण धर्मः। तर्हि कयोः आक्षेपः कर्तव्यः? उपमानोपमेयोः सामान्य धर्मः साधारण धर्मः, उपमानोपमेयोः भेदे सति साधारण धर्मः यत्र वर्ण्यते तत्र उपमा। इदं परिनिष्ठितं लक्षणं भवति। भेदे इति पदं तत्र अनन्वयादिलङ्कारेषु अतिप्रसक्तिवारकं पदं वर्तते। तत्र उपमानम् उपमेयं तत्र भेदः न दृश्यते। अतः इतोपि साधर्म्य सादृश्य मध्ये अंतरम अस्ति न वा तत्र पश्यन्तु। क्वचित् साधर्म्यं सादृश्यस्य पर्यायत्वेन व्याख्यातं वर्तते। सुंदरं सादृश्यं वाक्यार्थोपस्कारकम् उपमालंकृतिः इति जगन्नाथस्य लक्षणस्य दर्शनेनैव ज्ञायते। तत्र साधर्म्यस्य तत्र सादृश्य पर्याय प्रयोगः कृतः। कुत्रचिच्च सादृश्यं साधर्म्यं पदार्थान्तरम् इति उच्यते। अत्र उद्योत टीकाकारेषु उच्यते साधर्म्यं नाम सादृश्य प्रयोजकः साधारण धर्म विशेषः। साधर्म्यं तो सादृश्यं वर्तते पुत्रवत्, साधर्म्यं वर्तते पितृवत्। चंद्र इव मुखम इत्यत्र द्वयोः आह्लादकत्व रूप साधारण धर्मे सत्येव सादृश्यम् आनेतुं शक्यते। ऐसा टीकाकारों ने कहा। इसलिए जब में चंद्र और में सामान्य धर्म रहेगा तभी सादृश्य वहां बन सकता है। साधारण धर्मं विना सादृश्यं कथम उद्भवति इत्यतः साधर्म्यं नाम प्रयोजकः कारणं सादृश्यस्य प्रयोजकः हेतुभूतः साधारण धर्म विशेषः इति व्याख्यातं टीकासु। और सादृश्यं च साधारण धर्म प्रयोज्य धर्म विशेषः इति। साधारण धर्म का वह प्रयोज्य है, कर्म बताया। एवं नव्य नैयायिकाः ये सन्ति ते द्रव्य गुण कर्म सामान्य विशेष समवाया भावाः सप्त पदार्थाः इति रीत्या इति स्वीयं सिद्धान्तं खण्डयन्तः ते अष्टम पदार्थत्वेन सादृश्यं व्याख्यान्ति स्वीकुर्वन्ति। सादृश्य पदार्थ को स्वीकार करते हैं नव्य नैयायिक और कहते हैं सादृश्यम न पदार्थांतरम अपितु साधर्म्य पर्यायः। साधर्म का पर्याय ही है। और सादृश्य को बोलते हैं सादृश्यम च तद भिन्ने सति तदगत भूयो धर्मवत्वं सादृश्यम। तद भिन्नत्वे सति तदगत भूयो धर्मवत्वं सादृश्यम। जैसे अब घटाइए उपमान भिन्नत्वे सति उपमानगत भूयो धर्मवत्वं सादृश्यम। जैसे चंद्रवत मुखम या चंद्रवन मुखम, यहां पर चंद्र भिन्नत्वे सति से तात्पर्य सकल पदार्थावृत्तित्वेन, सकल पदार्थ में जो न रहे अर्थात तद असाधारणीय, उसी में असाधारण रूप से रहे।
सकल पदार्थ में जिसकी वृत्तिता नहीं रहती है, अर्थात उसी पदार्थ में असाधारण रूप से वह धर्म रहता है। और तदगत भूयो धर्मत्वम, और उसी उपमान में ही, उस में ही भूयो धर्मत्व क्या है, उस चंद्र में ही आह्लादकत्वादि भूयो धर्मत्व है। इसलिए मुखे चंद्र सादृश्यम भवति, उन्होंने ये कहा है। तो आप देखेंगे कहीं भी तो कुछ टीकाकारों में वैमनस्य है, कुछ लोग सादृश्यम साधर्म्यम च भिन्न पदार्थतया स्वीकुर्वन्ति, कुत्रचित् च समान पदार्थतया स्वीक्रियते, कुत्रचित् च कुत्रचित् च सादृश्य पदार्थः अन्य रूपतया व्याख्यातः वर्तते। अलंकार शास्त्रस्य नागेशादि टीकाकाराणां मते तु सादृश्यं साधर्म्य एव, साधर्म्यं सादृश्यम एव। अग्रे चलामः। तो उपमा मम्मटस्य उपमा लक्षणस्य सारा कहा, उपमानोपमेयोः भेदे सति सादृश्य प्रयोजकः साधारण धर्म संबंधः एव उपमा इति। एकः प्रश्नः अस्ति, किं कार्यकारणयोः साधारण धर्म निरासस्य किं प्रयोजनम्? किं कार्यकारणयोः साधारण धर्मः न भवति वा? पश्यन्तु, अलंकारस्य इदमेव लक्षणं वैचित्र्यम् अलंकारः। सर्वेषु अलंकारेषु मूलभूततया तु वैचित्र्यं भवेदेव। यदि वैचित्र्योपपादकता नास्ति अलंकारेषु तर्हि अलंकारत्वं नास्ति तस्य। तो कार्यकारणयोः अपि कुत्रचित् नाटकेषु काव्येषु तत्र उपमा दर्शनं क्रियते। यथा भवन्तः प्रसिद्धम् उदाहरणम् अस्ति, पितेव पुत्रः सगुणः आसीत् रघुः विषये। रघु कीदृश आसीत्? पितेव पुत्रः सगुणः आसीत्। पिता के जैसे ही यथा दया दाक्षिण्य धर्मादि औदार्य आदि गुणवान यथा पिता आसीत् तथैव एषः अपि राज्यं शासितुं पुत्रमेवं गुणोपेतं चक्रवर्तिनुमाप्नुहि। तत्र किं पिता उपमानम् अस्ति, पुत्रः उपमेयं, पिता कारणं वर्तते, पुत्रः कार्यं वर्तते। तर्हि कार्यकारणयोः किं सादृश्यम् अस्ति न वा? साधारण धर्मः अस्ति न वा? तर्हि पुत्रं लभस्वात्मगुणानुरूपं भवन्तमीड्यं भवतः पितेव। तत्र रघुं राज्ञे रघवे आशिषं ददानस्य कस्यचित् उक्तिः वर्तते, पुत्रं लभस्वात्मगुणानुरूपं भवन्तमीड्यं भवतः पितेव। आप अपने आत्मगुणानुरूप जो है अपने पुत्र को प्राप्त करेंगे जो लोक मंगलकारी होगा, लोकस्तुत्य होगा। तो एवं एतादृशाः विकल्पाः सन्ति, किन्तु अत्र सर्वत्रापि कार्यकारणयोः यत् सादृश्यं वर्णितम् अस्ति तत् सहृदय हृदय रंजकं वर्तते, वैचित्र्योपपादकं वर्तते, चमत्कारजनकम् अस्ति। अतः अत्र भवत् यत् चमत्कार जनकं नास्ति तत्र न भवति इत्येव ग्राह्यम्। एवमेव अग्रे पश्यामः। उपमानेन उपमेयस्य तुलना भवति, सा तुलना गुणलेशतः भवति, किन्तु गुणेन भवति, क्रियया भवति, समान शब्दवाच्यत्वेन भवति। वयं यथा जानीमः, यथा क्रिया नाम चंद्र इव विभाति, अत्र भानक्रिया वर्तते। तो भानक्रियया तत्र किमस्ति, उपमानोपमेयो साधारण धर्मः व्यज्यते। एवमेव तत्र अस्ति कमलम् इव मुखं, गुणसाम्यम् अस्ति। कमले यादृशं सौन्दर्यं वर्तते, कमले यादृशं आकर्षकत्वं वर्तते, तव मुखेपि अस्ति, अतः आकर्षकत्वम्। एवमेव क्रियासाम्यं शब्दवाच्यत्व, समान शब्दवाच्यत्व।
तस्य उदाहरणमस्ति सकलकलंपुरमेतज्जातम्। पश्यन्तु केनचित् पुरं निरूप्यते, नगरं निरूप्यते, कथं सकलकलंपुरमेतज्जातम् नाम तत्र उत्सवकालः वर्तते। सर्वेपि उत्सवप्रियाः लोकाः परस्परं किम् उत्सवम् उल्लासयन्तः सन्ति, तो तेषां कोलाहलः वर्तते। तो कलकलेन कोलाहलेन सहितं कलकलेन कोलाहलेन सहितं यद् वर्तते तत् सकलकलं पुरम् अस्ति। एतत् शब्द साम्यत्वेन अन्यः अपि अर्थः अस्ति, सादृश्यार्थः। कः? कलाभिः सहितं सकलकलम्। तो सकलाभिः कलाभिः सहितं या सकलाः कलाः यस्मिन् तत् अस्ति चंद्रबिंबम। तो चंद्रबिंबम अस्ति अस्मिन् इति सकलकलं पुरम्। एवं रूपेण अत्र उपमायाः साधारण धर्मः न केवल गुणेन भवति, न केवलया क्रिया, अपि तु त्रिभिः धर्मैः साधारण धर्मः तत्र भवति। पश्यन्तु लोक प्रसिद्धि ग्रहणम् उपमालङ्कारयोः कः भेदः इति किञ्चित् निरूप्य अहं वाचम् अवसाययामि। उपमालङ्कारयोः कः भेदः? स एव भेदः यदा हेतुहेत्वभासयोः भेदः वर्तते। पश्यन्तु प्रसिद्धयोः उपमानोपमेयोः एव किं सादृश्यं कल्प्यते। यदि प्रसिद्धम् उपमानोपमेयं नास्ति चेत् तत् सादृश्यम् उपमा कल्पितुं वर्णयितुं न शक्यते। कथं? कुमुदम् इव मुखं प्रसिद्धं नास्ति, अप्रसिद्धमेव। कमलमेव मुखं प्रसिद्धम् अस्ति। बन्तुलेव मुखं, बन्तुलम् इव मुखं कश्चित् ब्रूयात्। बैंगन जैसा मुंह है, कोई कहे बंतुलम मुखम। तत्र किम अतिशय ईर्ष्या कारणेन कश्चित् ब्रूयात् बंतुलमुखा, काचित् वर्तते बंतुलमुखा। तर्हि तत्र किम उपमा भविष्यति, उपमालङ्कारः भविष्यति न वा? तत्र उपमालङ्कारः न भविष्यति। कुतः? उपमानस्य बंतुलस्य अप्रसिद्धत्वात्। अस्तु, तर्हि कः? तो उपमाभासः। सादृश्यं तु कयोः द्वयोः अपि कर्तुं शक्यते। कटमुखा, कटः इव मुखं यस्य, सादृश्यं तु कर्तुं शक्यते, किन्तु केवल सादृश्यवर्णनेन उपमा न भवति, अपि तु चमत्कार जनक सादृश्येन, अतएव सुंदरं सादृश्यम् उपमा। अतः तर्हि एतेषु स्थलेषु उपमाभासः भवति। यथा यः कौमारहरः स एव वरः, तत्र अनुप्रास व्यञ्जकानां रयफ हकारादीनां सत्त्वात् तत्र अनुप्रासः भवतु न। किमर्थं? प्रकृत शृंगार रसोपयोगी विरुद्धत्वात् तत्र अनुप्रासः नास्ति। तर्हि कः? अनुप्रासाभासः। एवमेव उपमालङ्कारयोः भेदः ज्ञातव्यः। भवतां सर्वेषां महतां भूयांसः प्रश्नाः भवितुम् अर्हन्ति। भवतां यदि काचित् जिज्ञासा अस्ति मादृशाय अल्पज्ञाय भवन्तः प्रकटयन्तु। अहं संभावयामि यत् ये दोषाः ते मदीयाः, यत् किञ्चित् भवतां हृदय रञ्जकारी जातमस्ति तत् गुरु प्रसादः एव अभ्युपगन्तव्यः। एवं मह्यम् अवकाशं कल्पितवद्भ्यः अध्यक्षपाद सहितेभ्यः, षडङ्गी महोदयेभ्यः, संयोजक महोदयेभ्यः, सर्वेभ्यः अपि पहुनापुण्येन प्रणामान् विसृज्ये। एवं च शतपति महोदयः यदि आमुखपटले विलसन्ति तान् प्रति मम प्रणामः सन्ति। एवं सर्वेभ्यः प्रणामान् विसृज्य विरमामि। धन्यवादः। न बहु शोभनं वस्तुतः तात्विकः विचारः अत्र उपस्थापितः आचार्यैः सौरभ महोदयैः। उपमा अस्माकं काव्यशास्त्रे प्रमुखं स्थानं वहति।
पुनश्च उपमां विहाय अलङ्कारस्य सत्त्वं नास्ति नाम जीवनं नास्ति। एतदर्थम् उपमा एव तदर्थमेव उक्तम् उपमा एका एव शैली या तु नृत्यति सम्पूर्ण काव्यरङ्गे। नाट्यशास्त्रकारापि तथैव वदन्ति यथा शैलुसिंह विना नाटकस्य सत्ता नास्ति तथैव उपमां विना काव्यस्य सत्ता नास्ति। यतोहि अलङ्कारः एव मुख्यः। तत्र कथम् अलङ्कारः मुख्यः इत्युक्ते यस्तावत् अलम् करोति अलम् क्रियते इत्यादि व्युत्पत्त्याः। अतएव कदाचित् गुणः अपि अलङ्कारपदेन उच्यते। एतदर्थं प्राचीनः अलङ्कारिकाः ये सन्ति ते तु रसमपि अलङ्कारपर्याये नीतवन्तः। किमर्थमिति कृते रसोऽपि काव्यस्य सौन्दर्यं वर्धयति। अतः वस्तुतः एकस्य दुरूह तत्त्वस्य विचारः अद्य आचार्य उपस्थापितः। वयं सर्वे धन्यधन्याः। इतः परम् अस्माभिः यदा कार्यक्रमः करिष्यते तदा तु आचार्यां सहयोगं भविष्यं वयं प्रार्थयामः। तेऽपि अस्मान् अवश्य अनुग्रहीष्यन्ति नास्त्यत्र सन्देहस्य अवसरः। ते तु अस्मदीयाः एव अस्माकं परिवारस्य सदस्याः तेषां मित्रवर्याः गुरवः धर्मेन्द्र महोदयापि धर्मानन्द महोदयापि अस्माकम् अत्यन्त प्रियाः। अतः तेभ्यः धन्यवादमहं व्याहरामि। इदानीं गतिकृष्ण आचार्य धर्मानंद राउत महोदयेभ्यः अपि प्रणामः। नमो नमः सर्वेषां कृते। अनंत पारम गतिकृष्ण आम महोदय श्रूयते? अग्रे सारयन्तु। अनंत पारम किल शब्द शास्त्रम स्वल्पस्य आयुः बहवस्य विघ्नाः सार तत्वग्राह्य मपास्य फल्गुः हंसेर्जथाखिर मिबाम्बु मध्य। सधन्यवाद भ्राता उपमा साम्य वाच्यमवैधर्म्यं वाच्यिक उपमाद्वयः। उपमान उपमेयस्य विषये स्वभाषणे भवन्तः सम्यक् प्रतिपादितवन्तः। वयं सर्वे उत्कृष्टेन सह निकृष्ट अथवा अनुकृष्टस्य विशेषण परिदर्शनं भवति उपमा। वयं सर्वे जानीमः उपमा कालिदासस्य भारवेरर्थगौरवं नैषधे पदलालित्यं माघे सन्ति त्रयो गुणाः। महोदयस्य काव्य प्रकाशानुसार उपमा विमर्शः अत्यंत सावलीलं सुंदरं हृदयस्पर्शी मर्मस्पर्शी व्याख्यानं च भवति। वेद उपनिषदादि माध्यमेन पूर्वं कथम उपमायाः वर्णनं महोदयस्य सम्भाषणेन सम्यक् रूपेण घोषितं भवति। चंद्रमुखी मृगनयनी इत्यादयः उपमायाः उदाहरणेन सम्यक् प्रतिपादितवन्तः। पाणिनीय व्याकरण शास्त्रे अपि उपमायाः सूत्रमपि प्रकाशितं भवति। गौतम सूत्रे अपि कीदृशम् उपमायाः सूत्रं वर्णित महोदयेभ्यः कथितवन्तः। नाट्यशास्त्रे भरतमुनिनामपि वर्णितं कृतवन्तः उपमायाः विषये। संस्कृते संस्कृतिज्ञया संस्कृते सकलकला संस्कृते सकलं शास्त्रं संस्कृते किं न विद्यते। यदि भारतीय ज्ञान परंपरायाम् उपमालंकारस्य महत्त्वं निश्चित रूपेण अवर्णनीय भवति। एतादृशं गवेषणात्मक व्याख्यानं निश्चित रूपेण वयं सर्वे लाभान्विताः भवेम। उपस्थितेभ्यः सर्वेभ्यः श्रोतृवर्गाणां कृते अपि मम धन्यवादं समर्पयामि। श्रोतृवर्गाः भारतस्य बहुविधं राज्यतः समन्विताः सन्ति। सर्वेषां मद्रं भद्रं मङ्गलं कुशलं च कामयामहे। अन्ते उपस्थितेभ्यः अनुपस्थितेभ्यः च सर्वेभ्यः धन्यवादं समर्पयामि। संयोजकरूपेण अहमपि धन्यं मन्ये। आगामिनी भानुवासरे यदि कापि सूचना भवेत् सूचयन्तु। डॉक्टर बुद्धेश्वर षडंगी महोदयः। हरि ओम भ्राता, हरि ओम। बुद्धेश्वर भ्राता कापि सूचना अस्ति चेत् प्रश्नं प्रष्टुम् अवसरः अस्ति वा?
प्रश्नः पृच्छन्तु नारायण नम्बूदरी महोदय यदि इच्छन्ति। अत्र वृद्धवानरमुखी इत्यत्र उपमा भवितुं शक्यते वा? किमिति? वृद्धवानरमुखी इति परिहासेन उच्यते किल? नैव तत्र उपमा तदेव भवितुम् अर्हति वा? उपमाभासः। अस्तु अस्तु। कारणं किमस्ति? सादृश्यं तु वयं कयोः द्वयोः केनचिदपि वस्तुना वयं सादृश्यं कल्पयितुं शक्नुमः, किन्तु ते उपमालङ्कारः तत्रैव भवति यद् उपमानं प्रसिद्धं स्यात्। यथा कमलम् एव मुखं, चन्द्रः एव मुखं प्रसिद्धं। मुखस्य उपमानत्वेन कमलं चन्द्रः कवि संप्रदाये इति पदार्थो प्रसिद्धौ, किन्तु कुमुदम् एव मुखं, मुखस्य उपमानत्वेन कुमुदम् इति कुत्रापि न वर्णितमस्ति। अतः कुमुदम् एव मुखम् इतिवत् अत्र न उपमालङ्कारः, उपमाभासः। अस्तु अस्तु, धन्यवादः। धन्यवादः नारायण नम्बूदरी महोदयः। शोभनं प्रश्नार्थम् उत्तरमपि सम्यक् दत्तवन्तः भ्राता। अधुना अहम् अनुरोधं करोमि अस्य कार्यक्रमस्य निर्देशक महोदयः शान्तिपाठं कर्तुम्। उमाकान्त पण्डा महोदयः, हरि ओम्। मन्ये न श्रूयते वा? हरि ओम्, श्रूयते मम ध्वनि? नारायण नम्बूदरी महोदय श्रूयते? ओ श्रूयते। उमाकान्त पण्डा महोदयः? अस्ति। शान्तिपाठं प्रारम्भयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, राप शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। इदानीं विश्वकल्याणार्थं मंगलं करिष्यामः। सर्वेभ्यः नमः, सर्वेभ्यः प्रणामः। सर्वे भवन्तु जयतु संस्कृतं जय भारतम रसायनम अनुसंधानम। जय